श्रीगुरुभ्यो नमः। हरिः ओम्। आसीत् पञ्चदशभिः पञ्चदशभिरस्तुवता पञ्चदशभिरिति पञ्चदशाभिः अस्तुवत क्षत्रम् क्षत्रमसृज्यत असृज्यतेन्द्रः इन्द्रोऽधिपतिः अधिपतिरासीत् अधिपतिरित्यधिपतिः आसीत् सप्तदशभिः सप्तदशभिरस्तुवता सप्तदशभिरिति सप्तदशाभिः अस्तुवत पशवः पशवो सृज्यन्त असृज्यन्त बृहस्पतिः बृहस्पतिरधिपतिः अधिपतिरासीत् अधिपतिरित्यधिपतिः आसीन्नवदशभिः नवदशभिरस्तुवता नवदशभिरिति नवदशाभिः अस्तुवत शूद्रार्यौ शूद्रार्यावसृज्येताम् शूद्रार्याविति शूद्रार्यौ असृज्येतामहोरात्रे अहोरात्रे अधिपत्नी अहोरात्रे इत्यहः रात्रे अधिपत्नी आस्ताम् अधिपत्नी इत्यधिपत्नी आस्तामेकविंशत्या एकविंशत्यास्तुवता एकविंशत्येत्येकविंशत्या अस्तुवतैकशभाः एकशभाः पशवः एकशभा इत्येकशभाः पशवो सृज्यन्त असृज्यन्त वरुणः वरुणोऽधिपतिः अधिपतिरासीत् अधिपतिरित्यधिपतिः आसीत् त्रयोविंशत्या त्रयोविंशत्यास्तुवता त्रयोविंशत्येधित्रयः विंशत्या अस्तुवत क्षुद्राः क्षुद्राः पशवः पशवो सृज्यन्त असृज्यन्त पूषा पूषाधिपतिः अधिपतिरासीत् अधिपतिरित्यधिपतिः आसीत् पञ्चविंशत्या पञ्चविंशत्यास्तुवता पञ्चविंशत्येति पञ्चविंशत्या अस्तुवतारण्याः आरण्याः पशवः पशवो सृज्यन्त असृज्यन्त वायुः वायुरधिपतिः अधिपतिरासीत् अधिपतिरित्यधिपतिः आसीत् सप्तविंशत्या सप्तविंशत्यास्तुवता सप्तविंशत्येति सप्तविंशत्या अस्तुवत द्यावा पृथिवी द्यावा पृथिवी द्यावा पृथिवी द्यावा पृथिवी द्यैताम् ऐताम् वसवः वसवो रुद्राः रुद्रादित्याः आदित्या अनुवि व्यायन् आयन् तेषामाधिपत्यम् आधिपत्यमासीत् आधिपत्यमित्याधिपत्यम् आसीन्नवविंशत्या नवविंशत्यास्तुवता नवविंशत्येति नवविंशत्या अस्तुवत वनस्पतयः वनस्पतयो सृज्यन्त असृज्यन्त सोमः सोमोऽधिपतिः अधिपतिरासीत् अधिपतिरित्यधिपतिः आसीदेकत्रिंशता एकत्रिंशतास्तुवता
एकत्रिगोंशतेत्येका त्रिगोंशता अस्तु प्रजाः प्रजा असृज्यन्त प्रजा इति प्राजाः असृज्यन्त यावानाम् यावानाम् चायावानाम् अयावानाम् चाधिपत्यम् आधिपत्यमासीत् आधिपत्यमित्याधिपत्यम् आसीत् त्रयस्त्रिगोंशता त्रयस्त्रिगोंशतास्तुवता त्रयस्त्रिगोंशते त्रयः त्रिगोंशता अस्तुवत भूतानि भूतान्यशाम्यन् अशाम्यन् प्रजापतिः प्रजापतिः परमेष्ठी प्रजापतिरिति प्रजापतिः परमेष्ठ्यधिपतिः अधिपतिरासीत् अधिपतिरित्यधिपतिः आसीदित्यासीत् इयमेव एव सा या प्रथमा व्यौच्छद् यौच्छदन्तः यौच्छदिति वि औच्छद् अन्तरस्या अस्याञ्चरति चरति प्रविष्टा प्रविष्टेति प्रविष्टा वधोर्जजान जजान नवगज्जनित्री नवगदिति नवगद् जनित्री त्रयः त्रय एनाम् महिमानः महिमानः सचन्ते सचन्त इति सचन्ते छन्दस्वती उषसा छन्दस्वती इति छन्दस्वती उषसा पेपिशाने पेपिशाने समानम् पेपिशाने इति पेपिशाने समानं योनिमनो अनुसञ्चरन्ति सञ्चरन्ति इति सञ्चरन्ति सूर्यपत्नी इति सूर्यपत्नी विचरतः चरतः प्रजानति केतुम् प्रजानति इति प्रजानति केतुम् कृण्वाणे अजरे कृण्वाणे इति कृण्वाणे अजरे भूरिरेतसा अजरे इत्यजरे भूरिरेतसेति भूरिरेतसा रतस्य पन्थामनो अनुतिस्रः तिस्र आगुः अगुस्त्रयः त्रयो घर्मासः घर्मासो अनुज्योतिषा ज्योतिषा आगुः अगुरित्यगुः प्रजामेका प्रजामिति प्राजाम् एका रक्षति रक्षत्यूर्जम् ऊर्जमेका एका व्रतमेका एका रक्षति देवयूनामिति देवयूनाम् चतुष्टोमो अभवत् चतुष्टोम इति चतुः स्तोमः अभवत्या या तुरीया यज्ञस्य पक्षावृषयः ऋषयो भवन्तीति भवन्ति गायत्रीम् दृष्टुभम् जगतीमनुष्टुभम् बृहद् अनुष्टुभमित्यनोस्तुभम् बृहदर्कम् युञ्जानाः सुवः सुभरा इदमितीदम् पञ्चभिर्धाता पञ्चभिरिति पञ्चाभिः धाताभि विदधौ दधाविदम् इदम् तासाः स्वसोरजनयत्
अजनयत् पञ्च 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 पञ्चेति पञ्च पञ्च तासामो उयन्ति यन्ति प्रयवेण प्रयवेण पञ्च प्रयवेणेति प्रयवेण पञ्च नानारूपाणि रूपाणि क्रतवः क्रतवो वसानाः वसाना इति वसानाः त्रिंशत्स्वसारः स्वसार उपयन्ति यन्ति निष्कृतम् निष्कृतगो समानम् निष्कृतमिति निःकृतम् समानम् केतुम् केतुम् प्रतिमुञ्चमानाः प्रतिमुञ्चमाना इति प्रतिमुञ्चमानाः ऋतोस्तन्वते तन्वते कवयः कवयः प्रजानतीः प्रजानतीर्मध्ये छन्दसः प्रजानतीरिति प्रजानतीः मध्ये छन्दसः परि मध्ये छन्दस इति मध्ये छन्दसः पर्यन्ति यन्ति भास्वतीः भास्वतीरिति भास्वतीः ज्योतिष्मती प्रतिमुञ्चते मुञ्चते नभः नभो रात्री रात्री देवी देवी सूर्यस्य सूर्यस्य व्रतानि व्रतानीति व्रतानि विपश्यन्ति पश्यन्ति पशवः पशवो जायमानाः जायमाना नानारूपाः नानारूपा मातुः नानारूपा इति नानारूपाः मातुरस्याः अस्या उपस्थे उपस्थरित्युपास्थे एकाष्टका तपसा एकाष्टकेत्येका अष्टका तपसा तप्यमाना तप्यमाना जजान गर्भम् गर्भम् महिमानम् महिमानमिन्द्रम् इन्द्रमितीन्द्रम् तेन तस्योऽनुवि व्यसहन्त असहन्त देवाः देवाहन्ता हन्तासुराणाम् असुराणामभवत् अभवच्छचीभिः शचीभिरिति शचीभिः अनानुजामनुजाम् अनानुजामित्यनानुजाम् अनुजाम् माम् अनुजामित्यनोजाम् मामकर्त अकर्त सत्यम् सत्यम् वदन्ति वदन्त्यनो अन्विच्छे इच्छ एतत् एतदित्येतत् भूयासमस्य अस्य सुमतौ सुमतौ यथा सुमताविति सुमतौ यथा यूयम् यूयमन्या अन्यावः गो अन्याम् अन्यामति अतिमा मा प्रयुक्ता युक्तेति युक्ता अहोन्मम मम सुमतौ सुमतौ विश्ववेदाः सुमताविति सुमतौ विश्ववेदा आष्ट विश्ववेदा इति विश्ववेदाः आष्टप्रतिष्ठाम् प्रतिष्ठामविदत् प्रतिष्ठामिति प्रतिष्ठाम् अविदद्धि हि गाधम् गाधमिति गाधम् भूयासमस्य अस्य सुमतो सुमतो यथा सुमताविति सुमतो यथा यूयम् यूयमन्या अन्यावः वो अन्याम् अन्यामति अधिमा मा प्रयुक्ता युक्तेति युक्ता पञ्चव्युष्टिः व्युष्टिरनो व्युष्टिरिति विवृष्टिः अनुपञ्च पञ्चदोहाः दोहा गाम् गाम् पञ्चनाम्नीम् पञ्चनाम्नी मृतवः
पञ्चनाम्नीमिति पञ्चनाम्नीम् ऋतवो नो अनुपञ्च पञ्चेति पञ्च पञ्चदिशः दिशः पञ्चदशेन पञ्चदशेन क्लुप्ताः पञ्चदशेनेति पञ्चदशेन क्लुप्ताः समानमूर्ध्निरभि समानमूर्ध्निरिति समानमूर्ध्निः अभिलोकम् लोकमेकम् एकमित्येकम् रथस्य गर्भः गर्भः प्रथमा व्यूषुषी व्यूषुष्यपाम् व्यूषुषीति ऊषुषी अपामेका एका महिमानम् बिभर्ति बिभर्तीति बिभर्ति सूर्यस्यैका एका चरति चरति निष्कृतेषु निष्कृतेषु धर्मस्य निष्कृतेषु धर्मस्यैका एका सविता सवितैका एकान्नी नियच्छति यच्छतीति यच्छति या प्रथमा व्यौच्छत्सा व्यौच्छदिति वि औच्छत् सा धेनुः धेनुरभवत् अभवद्यमे यम इति यमे सा नः पयस्वती पयस्वती धुक्ष्वा उत्तरामुत्तरागुंसमाम् उत्तरामित्युत्तराम् समामिति समाम् शुक्रऋषभानभसा शुक्रऋषभेति शुक्रऋषभा नभसा ज्योतिषा ज्योतिषा आगात् विश्वरूपा शबली विश्वरूपेति विश्वरूपा शबलीरग्निकेतुः अग्निकेतुरित्यग्निकेतुः समानमर्थम् अर्थग्स्वपश्यमाना स्वपश्यमाना बिभ्रति स्वपश्यमानेति सोऽपश्यमाना बिभ्रति जरामजले अजल उषः उषः आगाः अगा इत्यगाः ऋतूनाम् पत्नी प्रथमेयम् इयमा आगात् अह्नान्नेत्री जनित्री प्रजानामिति प्रजानाम् एका सती बहुधा बहुधोषः बहुधेति बहुधा उषो युच्छसि उच्छस्यजीर्मा अजीर्मा त्वम् पञ्जरयसि जरयसि सर्वमन्यत् अन्यदित्यन्यत् अग्ने जातान् प्रणुद नुदानः नः सपत्नान् प्रति प्रत्यजातान् अजातान् जातवेदः जातवेदो नुदस्व जातवेद इति जातवेदः नुदस्वेति नुदस्व अस्मे दीदिः अस्मेत्यस्मे दीदिः सुमना अहेडन् सुमना इति सोमनाः अहेडन् तव स्यागो शर्मन् त्रिवरोथ उद्भिद त्रिवरोथ इति त्रिवरोथः उद्भिदित्युदोद्भिद सहसा जातान् प्रणुद नुदानः नः
ब्रूहि प्रत्यजातान् अजातान् जातवेदः जातवेदोऽनुदस्व जातवेद इति जातवेदः नुदस्वेति नुदस्व अभिनः नो ब्रूहि ब्रूहि सुमनस्य मानः सुमनस्य मानो वयम् सुमनस्य मान इति सुमनस्य मानः वयगृह्स्याम स्याम प्रणुद नुदानः नः सपत्नानिति सपत्नान् चतुश्चत्वारिगुंशस्तोमः चतुश्चत्वारिगुंश इति चतुश्चत्वारिगुंशः स्तोमो वर्चः वर्चो द्रविणम् द्रविणगो षोडशः षोडशस्तोमः स्तोम ओजः ओजो द्रविणम् द्रविणम् पृथिव्याः पृथिव्याः पुरीशम् पुरीशमसि अस्यप्सः अप्सो नाम नामेति नाम एवश्छन्दः छन्दो वरिवः वरिवश्छन्दः छन्दः शम्भोः शम्भोश्छन्दः शम्भोरिति शम्भोः छन्दः परिभोः परिभोश्छन्दः परिभोरिति परिभोः छन्द आच्छद आच्छन्दः छन्दो मनः मनश्छन्दः छन्दो व्यजः व्यजश्छन्दः छन्दः सिन्धुः सिन्धुश्छन्दः छन्दः समुद्रम् समुद्रम् छन्दः छन्दः सलिलम् सलिलम् छन्दः छन्दः संयत् संयच्छन्दः संयदिति संयत् छन्दो वियत् वियच्छन्दः वियदिति वियत् छन्दो बृहत् बृहच्छन्दः छन्दो रथन्तरम् रथन्तरम् छन्दः रथन्तरमिति रथन्तरम् छन्दो निकायः निकायश्छन्दः निकाय इति निकायः छन्दो विवधः विवधश्छन्दः विवध इति विवधः छन्दो गिरः गिरश्छन्दः छन्दो भ्रजः भ्रजश्छन्दः छन्दः सष्टुप् सष्टुप्छन्दः सष्टुरिति सास्तुप् छन्दोऽनुष्टुप् अनुष्टुप्छन्दः अनुष्टुपित्यनोस्तुप् छन्दः ककुत् ककुच्छन्दः छन्दस्त्रिककुत् त्रिककुच्छन्दः त्रिककुदिति त्रिककुत् छन्दः काव्यम् काव्यम् छन्दः छन्दोऽङ्कुपम् अङ्कुपम् छन्दः छन्दः पदपङ्क्तिः पदपङ्क्तिश्छन्दः पदपङ्क्तिरिति पदापङ्क्तिः छन्दोऽक्षरपङ्क्तिः अक्षरपङ्क्तिश्छन्दः अक्षरपङ्क्तिरित्यक्षरपङ्क्तिः छन्दो विस्तारपङ्क्तिः विस्तारपङ्क्तिश्छन्दः विस्तारपङ्क्तिरिति विस्तारपङ्क्तिः छन्दः क्षुरः क्षुरो भृज्वान् भृज्वान् छन्दः छन्दः प्रच्छद् प्रच्छच्छन्दः छन्दः पक्षः पक्षश्छन्दः छन्द एवः एवश्छन्दः छन्दो वरिवः वरिवश्छन्दः छन्दो वयः वयश्छन्दः छन्दो वयस्कृत् वयस्कृच्छन्दः वयस्कृदिति वयः कृत् छन्दो विशालम् विशालम् छन्दः विशालमिति विशालम् छन्दो विस्पर्धाः विस्पर्धाश्छन्दः विस्पर्धा इति विस्पर्धाः छन्दश्छदिः छदिश्छन्दः छन्दो दूरोहणम् दूरोहणम् छन्दः दूरोहणमिति दूरोहणम् छन्दस्तन्द्रम् तन्द्रम् छन्दः छन्दोऽङ्काङ्कम् अङ्काङ्कम् छन्दः छन्द इति छन्दः अक्षरभृत्राणि भृत्राणि जङ्घनत् जङ्घनद्रविणस्युः द्रविणस्युर्विपन्यया विपन्ययेति विपन्यया
समिद्धः शुक्रः समिद्ध इति संविद्धः शुक्र आहुतः आहुत इत्याहुतः त्वं सोमा सोमासि असि सत्पतिः सत्पतिस्त्वं सत्पतिरिति सत्पतिः त्वं राजा राजोग उत वृत्रः वृत्रहेति वृत्राः त्वं भद्रः भद्रो असि असि क्रतुः क्रतुरिति क्रतुः भद्राते ते अग्ने अग्ने स्वनीका स्वनीक सन्दृक् सनीकेति सो अनीका सन्दृग्घोरस्य सन्दृगिति सन्दृग् घोरस्य सतः सतो विषुणस्य विषुणस्य चारुः चारुरिति चारुः नयत् यते ते शोचिः शोचिस्तमसा तमसा वरन्द वरन्दना न ध्वस्मानः ध्वस्मानस्तनुवि तनुभिरेपः रेपा आधुः धुरिति धुः भद्रन्ते ते अग्ने अग्ने सहसिन्न सहसिन्ननीकम् अनीकमुपाके उपाक आरोचते रोचते सूर्यस्य सूर्यस्येति सूर्यस्य वृषदृशे वृषे ददृशे ददृशे नक्तया नक्तयाचित् चिदरोक्षितम् अरोक्षितम् दृशे दृश आरूपे रूपे अन्नम् अन्नमित्यन्नम् सैहा येनानीकेन अनीकेन सुविदत्रः सुविदत्रो अस्मे सुविदत्र इति सुविदत्रः अस्मे यष्टा अस्मे इत्यस्मे यष्टा देवान् देवागो आयजिष्ठः आयजिष्ठः स्वस्ति आयजिष्ठ इत्यायजिष्ठः स्वस्तीति स्वस्ति अदब्धो गोपाः गोपा उत गोपा इति गोपाः उतरः नः परस्पाः परस्पाग्ने परस्पा इति परः पाः अग्ने द्युमद् द्युमदुत द्युमदिति द्युमद् उत रेवत् रेवद्दिदीः दिदीः दिदीः स्वस्ति नः नो दिवः दिवो अग्ने अग्ने पृथिव्याः पृथिव्या विश्वायुः विश्वायुद्धेः विश्वायुरिति विश्वा आयुः धेहि यजथाय यजथाय देवा देवेति देवा यत्सेमहि सेमहि दिविजाता दिविजात प्रशस्तम् दिविजातेति दिविजाता प्रशस्तम् तत् प्रशस्तमिति प्राशस्तम् तदस्मासु अस्मासु द्रविणम् द्रविणम् धेहि धेहि चित्रम् चित्रमिति चित्रम् यथा होतः होतर्मनुषः मनुषो देवताता देवताता यज्ञेभिः देवतातेति देवताता यज्ञेभिः सूनो सूनो सहसः सूनो इति सूनो सहसो यजासि यजासीति यजासि एवानः नो अद्य अद्य समना समना समानान् समानानुषन् उषन्नग्ने अग्न उषदः उषदो यक्षि यक्षि देवान् देवानिति देवान् अग्निमीडे ईडे पुरोहितम् पुरोहितम् यज्ञस्य पुरोहितमिति पुरोहितम् यज्ञस्य देवम् देवमृत्विजम् ऋत्विजमित्युत्विजम्
होतारगो रत्नधातमम् रत्नधातममिति रत्नधातमम् वृषा सोमा सोमद्युमान् द्युमागो असि द्युमानिति द्युमान् असि वृषा वृषा देव देववृषव्रतः वृषव्रत इति वृषाव्रतः वृषा धर्माणि धर्माणि दधिषे दधिष इति दधिषे सान्दपना इदम् सान्दपना इति सान्दपनाः इदगो हविः हविर्मरुतः मरुतस्तत् तज्जुजुष्टन जुजुष्टनेति जुजुष्टन युष्मागोदी ऊदी ऋषादसः ऋषादस इति ऋषादसः यो नः नो मर्दः मर्दो वसवः वसवो दुरुहृणायुः दुरुहृणायुस्तिरः दुरुहृणायुरिति दुरुहृणायुः तिरः सत्यानि सत्यानि मरुतः मरुतो दिघागोसात् दिघागोसादिति दिघागोसात् द्रुहः पाशम् पाशम् प्रति सः समुजीष्ट मुजीष्टतपिष्ठेन तपिष्ठेन तपसा तपसा हन्तन हन्तनादम् तमिति तम् संवत्सरेणा मरुतः संवत्सरेणा इति संवत्सरेणाः मरुतः स्वर्गाः स्वर्गारुक्षयाः स्वर्गा इति सो अर्काः उरुक्षयाः सगणाः उरुक्षया इत्युरुक्षयाः सगणा मानुषेषु सगणा इति सगणाः मानुषेष्विति मानुषेषु अस्मत्पाशान् प्रमुञ्चन्तु मुञ्चन्त गोहसः अगोहसः सान्तपनाः सान्तपनामधिराः सान्तपना इति सान्तपनाः मधिरामादयिष्णवः मादयिष्णव इति मादयिष्णवः पिप्रीः देवान् देवागो उषदः उषतो यविष्ठा यविष्ठ विद्वान् विद्वागो अतोन् अतोगो ऋतुपते ऋतुपते यजा ऋतुपत इत्युतुपते यजेह इहेतिह एदैव्याः दैव्या अर्तिजः अर्तिजस्तेभिः तेभिरग्ने अग्ने त्वम् त्वमो होद्रोणामसि अस्यायजिष्ठः आयजिष्ठ इत्यायजिष्ठः अग्ने यत् यदद्य अद्य विषः विशो अध्वरस्य होतः होतः पावकशोचे शोचे वेः वेश्वम् त्वगोहि यज्वा यज्वेति यज्वा अता यजासि यजासि महिना महिनावि वियद् यद्भूः भूर्हव्या हव्यावः वह यविष्ठा यविष्ठया याते ते अद्या अद्येत्यद्या अग्निना रयिम् रयिमश्नवत् अश्नवत्पोषम् पोषमेव एव दिवे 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 दिव इति दिवे दिवे यशसम् वीरवत्तमम् वीरवत्तममिति वीरवत्तमम् गजस्थानो अमीवः गजस्थान इति गजस्थानः अमीवः वसुवित् अमीवहेत्यमीवः वसुवित्पुष्टिवर्धनः वसुविदिति वसुवित् पुष्टिवर्धन इति पुष्टिवर्धनः सुमित्रः सोम सुमित्ररिति सोमित्रः सोमनः नो भव भवेति भव गृहमेधास गृहमेधास इति गृहमेधास
आगता गतमरुतः मरुतो मापा अपभूतना भूतनेति भूतना प्रमुञ्चन्तो नः प्रमुञ्चन्त इति प्रमुञ्चन्तः नो अगुंहसः अगुंहसवित्यगुंहसः पूर्वेभिः ददाशिम शरद्भिः शरद्भिर्मरुतः शरद्भिरिति शरद्भिः मरुतो वयमिति वयम् महोभिश्चर्षणीनाम् महोभिरिति महाभिः चर्षणीनामिति चर्षणीनाम् प्रबुद्धिया बुद्धिया ईरते वः वो महागोंसि प्रणामानि नामानि प्रयज्यवस्तिरध्वम् प्रयज्यवरिति प्रयज्यवः तिरध्वमिति तिरध्वम् सहस्रम् दम्यम् भागमेकम् एतम् गृहमेधीयम् मरुतः गृहमेधीयमिति गृहमेधीयम् मरुतो जुषध्वमिति जुषध्वम् उभयम् यमेति एति युवतिः सुदक्षम् दोषाः सुदक्षमिति सुदक्षम् दोषावस्तोः मस्तोरहविष्मति घृताचीति घृताची उपस्वा स्वैनम् तेन परमतिः अरमतिर्वसूयुः वसूयुरिति वसूयुः इमो इतीमो अग्ने भीततमानि हव्या भीततमानीति भीतातमानि हव्याजस्रः अजस्रो वक्षि देवतादिमच्छा देवतादिमिति देवतादिम् अच्छेद्यच्छा प्रतिनः ईगो सुरभीणि वियन्त्विति वियन्तु क्रीडम् वः श्रद्धो मारुतमनर्वाणम् अनर्वाणको रथे शुभमिति रथे शुभम् कण्वा प्रगायता गायतेति गायता अद्यासोना न ये मरुतः स्वञ्चो यक्षदृशो न यक्षदृश इति यक्षदृशः न शुभयन्त मर्या इति मर्याः ते हर्म्येष्ठाः शिशवः हर्म्येष्ठा इति हर्म्येष्ठाः शिशवो न शुभ्राः शुभ्रा वत्सासो न प्रक्रीडिनः पयोधाः प्रक्रीडिन इति प्रक्रीडिनः पयोधा इति पयः धाः येषामज्मेषु मिथुरेव इव रेजते भूमिर्यामेषु यद्धा युञ्जते शुभ इति शुभे ते क्रीडयो धुनयो भ्राजदृष्टयः स्वयम् भ्राजदृष्टय इति भ्राजत अष्टयः स्वयम् महित्वम् महित्वमिति महित्वम् कलयन्त धूतयः धूतय इति धूतयः उपःपरेषु उपःपरेष्वित्युपःपरेषु यदजिध्वम् ययिम् वयः वय इव मरुतः केनचित्पथा पथेति पथा शोचन्ति कोशाः कोशा उपवः वो रथेष्वा आघृतम् घृतमुक्षत
उक्षता मधुवर्णम् मधुवर्णमर्चते मधुवर्णमिति मधुवर्णम् अर्चत इत्यर्चते अग्निमग्निको हवीमभिः अग्निमग्निमित्यग्निम् अग्निम् हवीमभिः सदा हवीमभिरिति हवीमाभिः सदा हवन्त हवन्त विष्पतिम् विष्पतिमिति विष्पतिम् हव्यवाहम् पुरुप्रियम् हव्यवाहमिति हव्यवाहम् पुरुप्रियमिति पुरुप्रियम् करोहि हि शश्वन्तः शश्वन्त ईडते ईडते सृजा सृजा देवम् देवम् घृतश्च्युता घृतश्च्युतेति घृताश्च्युता अग्निको हव्याय हव्याय वोढवे वोढवलिति वोढवे इन्द्राग्निरोचना इन्द्राग्निन्द्र अग्नि रोचना दिवः दिवस्न्यथत् स्न्यथद्वृत्रम् वृत्रमिन्द्रम् इन्द्रम् वः वो विश्वतः विश्वतस्परि परीन्द्रम् इन्द्रम् नरः नरो विश्वकर्मन् विश्वकर्मण हविषा विश्वकर्मन्निति विश्वकर्मन् हविषा वावृधानः वावृधानो विश्वकर्मन् विश्वकर्मण हविषा विश्वकर्मन्निति विश्वकर्मन् हविषा वर्धनेन वर्धनेनेति वर्धनेन श्रियः कान्दाय कल्याण निधये निधये